वैकुण्ठवर्धितबलोदभवत्प्रसादादम्बोजयोनिरसृज किल जीवदेहान् स्तास्नूनि भूरुहमयानि तदा तिरश्चाम् जाधीर्मनुष्यनिवहानभिदेवभेदान् वैकुण्ठ वर्धित बलः अद भवत्प्रसादाद् अम्बोजयोनिः असृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तदा तिरश्चाम् जाधीः मनुष्यनिवहान् अभि देवभेदान् मिथ्याग्रहास्मि मदिरागविकोपभीतिरज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानधूनस्तेने त्वदीयचरणस्मरणं विशुद्ध्यै मिथ्याग्रहास्मि मदिराग विकोपभीतिः अज्ञानवृत्तिम् इति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानधूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावल्ससर्जमनसा सनगं सनन्दं भूयः सनातनमुनिं च सनल्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानास्तोत्पादभक्तिरसिका जगृहुर्नवाणीम् तावद् ससर्ज मनसा सनगं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहु न वाणीम् तावत् प्रगोपमुदितं प्रतिरुन्धदोऽस्या भ्रूमध्यदो जनिमृडो भवदेकदेशा नामानि मे कुरु पदानि जहाविरिञ्जेत्यादौ रुरोध किल तेन स रुद्रनामा तावद् प्रगोपम् उदितं प्रतिरुद्धदः अस्य भ्रूमध्यदः अजनि मृडः भवदेकदेशः नामानि मे कुरु पदानि जहा विरिञ्च इति आदौ रुरोध किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विदाय दयिता वनिताश्च दत्त्वा तावन्द्यदत्त पदानि भवल्प्रणुन्ना प्राह प्रजाविरजनाय जसादरं तम् एकादशाह्वयतया च विभिन्नरूपं रुद्रं विदाय दयिता वनिताः च दत्त्वा तावन्ति अदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय जसादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्ग सम्भूर्यमाण भुवनत्रयभेदचेता मामा प्रजा सृजतपश्चरमङ्गलायेत्याजष्टदं कमलभूर्भवदीरिदात्मा रुद्राभिसृष्ट भयदाकृति रुद्रसङ्ग सम्पूर्यमाण भुवनत्रयभेदचेताः मामा प्रजाः सृज तपः चर मङ्गलाय आजष्टदं कमलभूः भवदीरिदात्मा
तस्यादसर्गरसिकस्य मरीचिरत्रीस्तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्या अङ्गादजायद भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासा तस्य अद सर्गरसिकस्य मरीचिः अत्रि तत्र तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायद भृगुः च वसिष्ठदक्षौ श्रीनारदः च भगवन् भवदङ्घ्रिदासः धर्मादिगानभिसृजन्नदकर्दमं च वाणीं विदाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैरुद्बोधितश्च विरराम तमो विमुञ्चन् धर्मादिगान् अभिसृजन् अद कर्दमं च वाणीं विदाय विधिः अङ्गज सङ्कुलः अभूत् त्वद्बोधितैः सनकदक्षमुखैः तनूजैः उद्बोधितः च विरराम तमः विमुञ्चन् वेदान् पुराणनिवहानभि सर्ववेद्या कुर्वन्निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिमप्रानुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहान् अभि सर्वविद्या कुर्वन् निजानन गणाः चतुरानन असौ पुत्रेषु तेषु विनिधाय सह सर्गवृद्धिम् अप्राप्नुवन् तव पदाम्बुजम् आश्रितः अभूत् जानन्नुभायमददेहमजो विभज्य स्त्रीपुंसभावमभजन्मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् जानन् उपायम् अद देहम् अजः विभज्य स्त्रीपुंसभावम् अभजन् मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयन् त्वं गोविन्द मारुतपुरेश निरुन्दिरोगान्